ओम श्रीगुरुभ्यो नमः। हरि ओम्। प्राक्कक्षायां लट् पदस्य लट् लकारस्य अर्थः कः इत्येवं विचार्य तस्य अन्वयः को भवति इत्येवमपि दृष्टम्। अनन्तरं शक्यतावच्छेदकं किम् इत्यत्र मतभेदाः दृष्टाः। इदानीं लिडादीनाम् अर्थाः निरूप्यन्ते। लिडर्थः लिट् आरभ्य अन्तिपर्यन्तमपि तेषाम् अर्थाः निरूप्यन्ते। लिडर्थः तदन्वयप्रकारश्च एवं लिडर्थोऽपि भूत अनद्यतनत्वविशिष्टपारोक्ष्यरूपः भावनायाम् अन्वेति। लिट् लकारः द्वितीयः लकारः, तस्य अर्थः भूतत्वम् अनद्यतनत्वम् एवञ्च पारोक्ष्यम् इति त्रयम्। भूतत्वम् अनद्यतनत्वं पारोक्ष्यं तदेव अत्र उक्तं भूत अनद्यतनत्वविशिष्टपारोक्ष्यम् इति। एतत् तृतीयमपि भावनायामेव अन्वेति इत्येवम्। तादृशपारोक्षरूपः लिडर्थोऽपि भावनायामेव अन्वेति। तत्र प्रत्येकम् अर्थः उच्यते। भूतत्वं नाम किम्, अनद्यतनत्वं नाम किम्, एवञ्च पारोक्ष्यं नाम किमित्येवम्। तत्र भूतत्वं लिडुच्चारणकालेन ध्वंसप्रतियोगि क्षणवत्वम् इत्येवम्। लिड् उच्चारणकालीनः यः ध्वंसः, कस्य ध्वंसः इति चेत् क्षणस्य ध्वंसः। पाठभेदः अस्ति। लिडुच्चारणकालीनः क्षणध्वंसः यः अस्ति इत्येवम्। लिडुच्चारणकालीनक्षणध्वंसप्रतियोगि क्षणवत्वमित्येवं। कालीनत्वं ध्वंसविशेषणम्। अतः लिडुच्चारणकालीनः यः ध्वंसः तादृशध्वंसप्रतियोगि क्षणवत्वम् एव भूतत्वं। समन्वयार्थं लिडुच्चारणं यस्मिन् काले क्रियते, लिड् उच्चारणं वर्तमानकाले क्रियते। इति सामान्यतः पपाच इति अत्र उदाहरणमुक्तमस्ति। सीता पपाच इत्येवम् इति उच्यते। तर्हि बहुपूर्वं त्रेतायुगे सीतया पाकः कृतः आसीत्, पपाच इत्येवम् उच्यते। लिडुच्चारणम् इदानीं कृतमस्ति। तर्हि लिडुच्चारणकालः वर्तमानकालः। वर्तमानकालिकः यः ध्वंसः, वर्तमानकाले विद्यमानः ध्वंसः नाम ध्वंसः इदानीं वर्तते चेत् प्रतियोगी पूर्वमासीत्, प्रतियोगिनः नाशः जातः नाम प्रतियोगी पूर्वमासीत् इत्येवम् अवगम्यते। तर्हि लिडुच्चारणकालीनः यः ध्वंसः तादृशध्वंसप्रतियोगी यः क्षणः त्रेतायुगीयः क्षणः। यतोहि त्रेतायुगीयः क्षणः इदानीं नास्ति, इदानीम् अन्यः क्षणः वर्तते। अतः तादृश ध्वंसस्य प्रतियोगी यः त्रेतायुगीयः क्षणः, तद् क्षणवत्वं तस्यां कृतौ पपाच इत्यत्र सीतायाः या कृतिः आसीत् तस्यां कृतौ अस्ति। तादृशक्षणवत्वमपि कालिकसम्बन्धेन इत्येवम् अत्र सम्बन्धः भूतत्वस्य परिष्कारः अस्माभिर्दृष्टः। इदं यद् भूतत्वमस्ति तादृशक्षणवत्वमिति तत् कालिकसम्बन्धेन कृतौ अन्वेति। सीतायाः या कृतिः, सीता पपाच इत्यत्र सीतायाः या कृतिः अस्ति तस्यां कृतौ कालिकसम्बन्धेन नाम कालिकसम्बन्धावच्छिन्नवृत्तितासम्बन्धेन अन्वेति इत्येवम्। तत्रापि इदञ्च अन्तिमकृतौ एव। तेन अनेकदिनसाध्यपाकस्थलेपि आद्यकृतिध्वंसे ध्वंसकाले न पपाच इति लिट् प्रयोगः। एकः कश्चन पदार्थः सः अनेकैः दिवसैः साध्यः, अनेकदिवसपाकसाध्यः कश्चन पदार्थः इत्येवम्। अत्र औषधार्थं किञ्चित् घृतं भवति। तस्य घृतस्य अनेकदिनपर्यन्तं क्वाथः क्रियते इत्येवं। प्रायः एकपक्षपर्यन्तमपि क्वाथः क्रियते, तदुत्तरकाले किञ्चित् निष्पद्यते इत्येवं किञ्चिदस्ति। औषधार्थमेवं क्रियते। तर्हि अनेकदिनसाध्यं पाकाख्यं कर्म वर्तते। तत्र पपाच इत्येवं किञ्चित् प्रयोगः भवति चेत् तत्र श्रमः अस्ति। यदि अन्तिमकृतौ इति यदि नोच्यते चेत् कथं दोषः इत्यदि उच्यते। अनेकदिनसाध्यपाकः अस्ति, तत्स्थले आद्यकृतिध्वंसः अस्ति। प्रथमदिनसम्बन्धिनी कृतिः नष्टा, द्वितीयदिने इदानीं प्रायः दशमदिने वर्तामहे, इतोपि पाकः जायमानः अस्ति। प्रथमदिनस्था कृतिः इदानीं नास्ति। तर्हि दशमदिनेपि पपाच इति पदप्रयोगः स्यात्। किमर्थमिति चेत्
तत्र तादृशलिडुच्चारणकालीन ध्वंसप्रतियोगिक्षणवत्वं तत्र घटते इत्यादि श्रमः स्यात्। अतः तद्वारणार्थम् अन्तिमकृतौ इत्येवं वक्तव्यम्। यद्यपि पारोक्षेण वारयितुं शक्यते, परन्तु येन प्रथमदिनीया कृतिर्न दृष्टा, येन पुरुषेण प्रथमदिनीया कृतिर्न दृष्टा, न दृष्टा नाम प्रथमदिनीयकृतिसम्बन्धः यस्य नास्ति, नाम येन तथा कृतिसम्बन्धि कर्म न दृष्टम् इति कृत्वा कृतेः यदि न भवति, तत्र इदानीं पुनः पारोक्षमपि वक्तुं शक्यते। पारोक्षमपि तत्र घटते। इतोपि पाकः जायमानः अस्ति, दशमं दिनमस्ति, येन पुरुषेण प्रथमदिनसम्बन्धि किञ्चित् न दृष्टं, तत्र पारोक्षमपि वक्तुं शक्यते, अनद्यतनत्वमपि वक्तुं शक्यते, भूतत्वमपि वक्तुं शक्यते इति कृत्वा दशमदिने पाकवर्तमानता दशायामपि यत् प्रथमदिने आरब्धः पाकः सः इदानीमपि अनुवर्तते चेदपि पपाच इति पदप्रयोगः स्यात्। अतः तदनिष्टम्। अतः अन्तिमकृतौ, अन्तिमकृतिः नाम तादृश फलोपधायक अन्तिमकृतौ इत्याद्युच्यते। प्रकृत यदर्थं पाकः आरब्धः तत् फलं यदि जातं तर्हि तत्र अन्तिमकृतिः इत्येवं। फलोपधायककृतिकूटं, कृतिकूटे या अन्तिमा कृतिः तत्र अन्वयः वक्तव्यः। तत्काले इदानीं पाकवर्तमानता दशायां दशमे दिने एतत् फलं न लब्धं, नाम इतोपि पाकः जायमानः एव अस्ति, समीचीनतया फलनिष्पत्तिर्न जाता, अतः तत्र अन्तिमकृतिः नास्ति इति अन्तिमकृतवन्वयः इत्यादि इदानीं न भवति। यतोहि अन्तिमकृतिः नैव अस्ति इत्येवम्। अतः तत्र तस्य प्रयोगस्य अप्रामाणिकत्वं वक्तुं शक्यते इत्येवम्। अतः अनेकदिनसाध्यपाकस्थलेपि आद्यकृतिध्वंसकाले न पपाच इति लिट् प्रयोगः वार्यते। अतः अन्तिमकृतौ एव अन्वयः स्वीकार्यः। अन्तिमकृतौ अन्वयः एव प्रामाणिकः इत्येवम्। अथवा भूतत्वस्य परिष्कारः उक्तः, अन्यथापि वक्तुं शक्यते। लिडुच्चारणकालीन ध्वंसप्रतियोगिक्षणवत्वमिति गुरुभूतं। तदपेक्षया लिडुच्चारणकालीनः यः ध्वंसः तत् प्रतियोगित्वमित्येव वा भवतु, प्रतियोगिक्षणवत्वमिति पूर्वमासीत्, प्रतियोगित्वमिति वा भवतु। अत्र कथम् उपपादनीयम् इति चेत् लिड् उच्चारणं वर्तमानकाले भवति, सीता पपाच इत्येवं वर्तमानकाले भवति। तादृश लिडुच्चारणकालः वर्तमानकालः इत्येवं किञ्चित् स्वीक्रियताम्। वर्तमानकालः इत्युपलक्षणं। केनचित् काव्यादौ लिट् प्रयोगः कृतः, अतः तत्र वक्तुः कालः इति तथा ग्राह्यमस्ति। सामान्यतः मया प्रयोगः क्रियते इत्यभिप्रेत्य तथा उच्यते। लिडुच्चारणसम्बन्धी यः कालः, यः कश्चन कालः, लिडुच्चारणं यस्मिन् काले भवति सः कालः, तादृशकालवृत्तिः यः ध्वंसः, तादृशकाले विद्यमानः यः ध्वंसः, तस्मिन् काले विद्यमानः ध्वंसः ग्राह्यः। तस्मिन् काले विद्यमानः ध्वंसः सीता यः पाकः अस्ति तादृश अन्तिम कृतिः, तादृशकृतिध्वंसः अन्तिमकृतेः फलोपधायककृतिकूटघटकीभूत अन्तिमकृतेर्ध्वंसः इदानीमपि अस्ति। इदानीं नाम लिडुच्चारणकालेपि वर्तते। लिडुच्चारणकाले विद्यमानः ध्वंसः सीतया यत् त्रेतायुगे यः पाकः कृतः तादृशफलोपधायकपाकानुकूलकृतिकूट अन्तर्भूत अन्तिमकृतिध्वंसः तत्प्रतियोगित्वम् अन्तिमकृतौ अस्ति इति कृत्वा तत्प्रतियोगित्वं तादृशध्वंसप्रतियोगित्वम् एव भूतत्वं भवतु, क्षणादिकं निष्कासितं। प्रतियोगित्वं साक्षात् इदानीं कृतौ वक्तुं शक्यते। पूर्वं तावत् प्रतियोगित्वं क्षणे तादृशक्षणवत्वं कृतौ, इदानीम् अपेक्षा नास्ति, तादृशप्रतियोगित्वमित्येव भवतु इत्येवम्। इदानीं प्रतियोगित्वं पर्यन्तं यदि भूतत्वमुच्यते तर्हि कालिकसम्बन्धेन अन्वयः इत्याद्यपेक्षा नास्ति, स्वरूपसम्बन्धेन अन्तिमकृतौ अन्वेति इत्येव वक्तव्यं। स्वरूपसम्बन्धेन अन्तिमकृतौ अन्वेति, प्रतियोगित्वं स्वरूपसम्बन्धेन अन्वेति इत्येवम्। अत्रापि गौरवमस्ति। लिडुच्चारणकालीनध्वंसप्रतियोगित्वम् इत्याद्यपेक्षया लिडुच्चारणकालः एव वा लिडर्थः भवति। लिडर्थः कः? लिडुच्चारणकालः अथवा लिडेव वा पूर्ववत्। यथा लट् इत्यस्य अर्थः कः इति चेत् लट् एव, तद्वत् लिट् इत्यस्य अर्थः कः? लिट् एव इत्येवं। लिडुच्चारणकालः इति वा भवतु, लिट् एव वा भवतु इति तृतीयपक्षः, चतुर्थश्च पक्षः इतोपि लाघवात्। अनयोः पक्षयोः अर्थस्य अन्वयः कथम् इत्येवं तत्र उच्यते। लिडुच्चारणकालः इति पक्षे वा लिट् एव लिडर्थः इति पक्षे वा अन्वयः कथम् इति चेत् तस्य च स्ववृत्तिध्वंसप्रतियोगित्वादिसम्बन्धेन तस्यामन्वयः। तस्य च
लिडुच्चारणकालस्य वा लिट् इत्यस्य वा लिटः वा स्ववृत्तिध्वंसप्रतियोगित्वादिसम्बन्धेन स्वं इदानीं तृतीयपक्षानुरोधेन उच्यते स्वं लिडुच्चारणकालः तादृशलिडुच्चारणकालवृत्तिः यः ध्वंसः तत्काले विद्यमानः ध्वंसः कः ध्वंसः सीतासम्बन्धी यः एतत् फलोपधायक पाकानुकूलकृतिकूट अन्तिमकृतिध्वंसः सः लिडुच्चारणकालवृत्तिः अस्ति तादृशध्वंसप्रतियोगित्वम् अन्तिमकृतौ अस्ति इति कृत्वा अनेन सम्बन्धेन लिडुच्चारणकालः एव भूतत्वम् इति भवति प्रकृतस्थले अन्यत्र भूतत्वम् अन्यादृशं भवतु प्रकृतस्थले एवं भवति इत्यर्थः वस्तुतः भूतत्वं नाम यत् प्रथमतः निरूपितं तत् एतत् परन्तु प्रकृते शाब्दबोधकाले तु एवं वदामश्चेदपि काचन अनुपपत्तिर्नास्ति इत्यभिप्रायेण एते पक्षाः आगताः अथवा लिट् अस्माभिः इदानीं किं चिन्त्यते लिट् शक्यः कः इत्येव चिन्त्यते वस्तुतः भूतत्वस्य परिष्कारः कर्तुं न प्रवृत्ताः लिट् शक्यः कः इत्येव विचारः क्रियते इत्येवं लिडेव वा पूर्ववत् अस्मिन्नपि पक्षे वक्तुं शक्यते स्वपदेन लिट् पदस्य लिट् इत्येव अर्थः पदमेव पदस्य अर्थः स्वमेव स्वस्य अर्थः इत्येवम् अतः स्वपदेन लिट् पदं तद्वृत्तिध्वंसः लिट् पदम् अस्मिन् काले अस्ति अस्मिन् काले विद्यमानः ध्वंसः त्रेतायुगीय सीतायाः या कृतिः अस्ति तत् कृतिध्वंसः तत् प्रतियोगित्वम् अन्तिमकृतौ अस्ति इति कृत्वा एवं रीत्यापि समन्वयः वक्तुं शक्यते अत्र आदिशब्दः प्रविष्टः अस्ति स्ववृत्तिध्वंसप्रतियोगित्वादिसम्बन्धेन इत्येवमस्ति अत्र आदिपदेन नञ्स्थले अन्यथा वक्तव्यं भवति नञ्स्थले तु नञ्स्थलेपि निरूपणीयम् अस्ति किल यथा पूर्वं पचति न पचति इत्येवं द्वेधा चिन्तितमासीत् पचति इत्यत्र कालिकसम्बन्धावच्छिन्न वृत्तितासम्बन्धेन अन्वयः अनन्तरं पचति इति न पचति इत्यस्मिन् स्थले वर्तमानकालवृत्त्यभावप्रतियोगित्वसम्बन्धेन अन्वयः इत्यादिकम् उक्तमासीत् तद्वदत्रापि सम्बन्धः नै अस्ति चेत् ईषदन्यथा सम्बन्धः भवति सीता न पपाच इति किञ्चित् स्वीक्रियते सीता न पपाच तर्हि पाकानुकूलकृतिः भूतकाले नासीत् इत्येवम् अर्थः वक्तव्यः अतः अत्र एवं वक्तव्यं भवति स्ववृत्तिध्वंसप्रतियोगि क्षणीय अभावप्रतियोगित्वम् इत्येवं सम्बन्धः वक्तव्यः अत्र स्वं लिडुच्चारणकालः लिट् इत्येवं किञ्चित् स्वीक्रियताम् तादृश लिड् वृत्तिः यः ध्वंसः कः ध्वंसः इति चेत् भूतकाले यः क्षणः आसीत् तस्य कस्यचित् ध्वंसः भूतकालिकः नाम त्रेतायुगे यः क्षणः आसीत् यस्मिन् क्षणे सीता पाकं न कृतवती तस्य क्षणस्य ध्वंसः अत्र ग्राह्यः तादृश स्ववृत्ति यः ध्वंसः तादृशध्वंसस्य प्रतियोगी अस्ति सः क्षणः कः क्षणः इति चेत् सीता यस्मिन् काले पाकं न कृतवती सः क्षणः ग्राह्यः तत् क्षणे विद्यमानः यः अभावः सीतायाः कृत्यभावः तादृश अभावप्रतियोगित्वं कृतौ अस्ति इत्येवं रूपेण सीता समवेत पाकानुकूल या कृतिः वर्तते तादृशी कृतिः लिड्वति लिड्वत्पञ्च केन सम्बन्धेन अभावप्रतियोगिनी या कृतिः अस्ति सीता समवेतपाकानुकूला कृतिः अभावप्रतियोगिनी इति तादृश अभावप्रतियोगिनी या कृतिः सा च पुनः लिड्वति अथवा लिडुच्चारणकालवती केन सम्बन्धेन इति चेत् स्ववृत्तिध्वंसप्रतियोगि क्षणीय अभावप्रतियोगित्वं ध्वंसप्रतियोगि क्षणवृत्ति अभावप्रतियोगित्वम् इत्येवं रूपः तत्र वक्तव्यः नाम स्ववृत्तिध्वंसप्रतियोगि क्षणः नाम भूतकालः अस्ति तादृश स्ववृत्तिध्वंसप्रतियोगि क्षणे विद्यमानः यः अभावः भूतकाले विद्यमानः अभावः तत् प्रतियोगित्वं यथा पूर्वं अभावप्रतियोगित्वम् इत्युक्तम् इदानीं भूतक्षणवृत्ति अभावप्रतियोगित्वं भूतक्षणो नाम तादृश लिट् वृत्ति अथवा लिडुच्चारणकालवृत्तिध्वंसप्रतियोगि क्षणः अतः लिडुच्चारणकालवृत्तिध्वंसप्रतियोगि क्षणवृत्त्यभावप्रतियोगित्वम् इत्येवं नञस्थले तत्र सम्बन्धः भवति इत्येवं वक्तव्यं भवति अतः स्ववृत्तिध्वंसप्रतियोगित्वादिसम्बन्धेन इति आदिशब्देन एवं स्वीकर्तुं शक्यते
ननाशयत्यादौ भूतत्वान्वयः पूर्ववत्। ननाश इत्यस्मिन् स्थलेपि तत्र भूतत्वस्य अन्वयः वक्तव्यः। पूर्ववत् नाम प्रतियोगित्वे अन्वयः भवति इति। पूर्ववत् नाम प्रतियोगित्वे अन्वयः इत्यर्थः इति। अस्मिन् स्थले ननाश एवं किञ्चित् वाक्यं स्वीकुर्मः। अयं कः अर्जुनः अथवा बभ्रुवाहनः अर्जुनस्य बाणं ननाश। बभ्रुवाहनः अर्जुनस्य बाणं ननाश इत्येवं किञ्चित् स्वीक्रियते। बभ्रुवाहनेन अर्जुनस्य यः बाणः तस्य नाशः कृतः इत्येवम् अर्थः। बाणस्य नाशः कृतः इत्येवम् इति एवं किञ्चित् स्वीकृतं। तत्र इदानीं बभ्रुवाहनः बाणं ननाश इत्येवं किञ्चित् वाक्यं स्वीकृतम्। अत्र भूतकालस्य नाम भूतकालस्य न भूतत्वस्य अन्वयः वक्तव्यः। कृतौ अन्वयः वक्तव्यः न क्षन्तव्यः प्रतियोगित्वे अन्वयः वक्तव्यः। आख्यातेन प्रतियोगित्वं लक्ष्यते। बभ्रुवाहनः बाणं ननाश इति मास्तु, तत्र एवं वक्तव्यं घटः नश्यति इतिवत् बाणः ननाश इति भवतु। बाणः ननाश बाणः नष्टः इत्येवम् अभिप्रायः वक्तव्यः। बभ्रुवाहनः बाणं ननाश इति न भवति, तत्र निच् अपेक्षते। निच् तथा सति निच् अपेक्षते। अत्र इदानीं सः प्रयोगः नेष्यते, मया दुष्टः प्रयोगः उक्तः। बाणः ननाश इत्येवम्। बभ्रुवाहनवशात् अर्जुनस्य बाणः ननाश इत्येवं। बभ्रुवाहनवशात् अर्जुनस्य बाणः नष्टः इत्यर्थः। बाणः ननाश इत्येवं वक्तव्यं। तत्र नाशः धात्वर्थः, प्रतियोगित्वम् आख्यातार्थः, अर्थः अस्ति भूतत्वम्। अस्य भूतत्वस्य प्रतियोगित्वे केन सम्बन्धेन अन्वयः इत्येवं वक्तव्यम्। भूतत्वान्वयः पूर्ववत् इति, पूर्ववत् इत्यंशः प्रतियोगित्वे अन्वयः इत्यस्मिन् अंशे दृष्टान्तः। सम्बन्धः स एव भवति इति नास्ति। पूर्वं तावत् नश्यति इत्यस्मिन् स्थले स्ववृत्त्युत्पत्तिकनाशीयत्वसम्बन्धः उक्तः आसीत्। इदानीं स्ववृत्त्युत्पत्तिकनाशीयत्वमिति वक्तुं न शक्यते। यतोहि तत्र तादृश स्वं नाम इदानीं तादृशपदं यदि लिट् इत्यादि पदं स्वीक्रियते, तद्वृत्ति उत्पत्तिः नास्ति। बाणस्य नाशः तत्क्षणे न उत्पन्नः इत्येवम् अस्ति अत्र श्रमः। अतः स्ववृत्त्युत्पत्तिकनाशीयत्वादिसम्बन्धः अत्र वक्तुं न शक्यते। तस्मात् अत्र ईषदन्यथा निरूपणीयं भवति। अन्यः सम्बन्धः वक्तव्यः भवति। कः सम्बन्धः इति चेत् स्ववृत्तिध्वंसप्रतियोगि क्षणवृत्त्युत्पत्तिकनाशीयत्वम् इत्येवं वक्तव्यं भवति। किमपि न, पूर्वं तावत् वर्तमानकालवृत्ति उत्पत्तिकनाशीयत्वमिति सम्बन्धः। इदानीं भूतकालवृत्ति उत्पत्तिकनाशीयत्वम् इत्येवं वक्तव्यं। भूतकालवृत्ति उत्पत्तिकनाशीयत्वसम्बन्धः इत्येवं सम्बन्धः वक्तव्यः। अत्र प्रकृते इदानीं भूतकालपर्यन्तं पूर्वोक्तः एव परिष्कारः भविष्यति। स्ववृत्तिध्वंसप्रतियोगि क्षणः, भूतक्षणः नाम स्ववृत्तिध्वंसप्रतियोगि क्षणः, तद्वृत्ति उत्पत्तिकनाशीयत्वम्। स्वम् इदानीं लिट् पदं, लिट् इति वा अथवा लिडुच्चारणकालः तृतीयपक्षे वा चतुर्थपक्षे वा चिन्तयामः। लिडुच्चारणकालः अथवा लिट् इत्येव वा स्वपदेन ग्राह्यः। तादृशस्ववृत्तिध्वंसक्षणः नाम भूतक्षणः भविष्यति। तादृशक्षणवृत्ति उत्पत्तिकनाशीयत्वं। भूतक्षणे उत्पत्तिर्यस्य, भूतक्षणवृत्तिः उत्पत्तिर्यस्य इत्येवं। उत्पत्तिर्यस्य नाशस्य, कस्य नाशः इति चेत् बाणस्य नाशः भूतक्षणे जातः अस्ति, भूतक्षणे उत्पन्नः आसीत्। अतः भूतक्षणे उत्पत्तिरासीत्। अतः भूतक्षणवृत्त्युत्पत्तिकनाशीयत्वं तस्यां प्रतियोगितायां वर्तते। अतः अस्मिन् स्थले नानाश इत्यस्मिन् स्थले ध्वंसप्रतियोगि क्षणवृत्त्युत्पत्तिकनाशीयत्वसम्बन्धः वक्तव्यो भवति इत्येवम्। अत्र सम्बन्धः भिद्यते इत्येवं। सम्बन्धः ईषद् भिद्यते, अन्यत् सर्वं पूर्ववदेव भविष्यति। अन्वयस्तु प्रतियोगित्वे एव इत्यर्थः। इति एतावता भूतत्वस्य परिष्कारः दृष्टः। द्वितीयः अर्थः अस्ति अनद्यतनत्वं। भूत अनद्यतनत्वविशिष्टपारोक्ष्यमिति अर्थत्रयम्। भूतत्वं
एवञ्च अनद्यतनत्वं पारोक्ष्यम् इत्यर्थत्रयं भूतत्वस्य विचारः समाप्तः। इदानीम् अनद्यतनत्वस्य विचारः उच्यते। अनद्यतनत्वं नाम लिडुच्चारणदिनभिन्नदिनवृत्तित्वम् इत्येवं। लिडुच्चारण यस्मिन् दिने भवति लिडुच्चारण अवच्छेदिकीभूतं यद्दिनं तदपेक्षया भिन्नं यद्दिनमस्ति तत् अनद्य दिनम्। अनद्यतनत्वं नाम तादृशदिनवृत्तित्वम् इत्येवं। लिडुच्चारणदिनपेक्षया भिन्नं दिनं तत् पूर्वमपि भवितुमर्हति उत्तरमपि भवितुमर्हति इत्येवं। लिडुच्चारणम् अस्मिन् दिने क्रियते, लिडुच्चारणम् अस्मिन् दिने क्रियते चेत् ततः पूर्वस्मिन् दिने अपि अनद्यतनत्वं वक्तुं शक्यते। दिनसम्बन्धित्वेन अनद्यतनत्वं वक्तुं शक्यते। अग्रिमदिनसम्बन्धित्वेन अनद्यतनत्वं वक्तुं शक्यते। यतोहि अग्रिममपि दिनं लिडुच्चारणदिनापेक्षया भिन्नमेव दिनमस्ति इत्येवं रीत्या। अतः अनद्यतनत्वम् एवं रीत्या इदं पूर्वमपि घटते उत्तरत्रापि घटते। अतः लिडुच्चारणदिनभिन्नदिनवृत्तित्वम् इत्येवम् अत्र अनद्यतनत्वस्य परिष्कारः भवति। इदमपि तावत् सोपाधिसम्बन्धेन अन्वयति। लिडुच्चारणदिनम् एतद्दिनं तद्भिन्नं दिनं सीतया पाकः यस्मिन् दिने कृतः अस्ति तद्दिनं तद्वृत्तित्वं कृतौ अस्ति, तादृशदिनवृत्तित्वम् अन्तिमकृतौ अस्ति इति कृत्वा तत्रापि वक्तुं शक्यते, तत्रापि अन्वयः वक्तुं शक्यते। इदम् अग्रे उच्यते एव, सामान्यतः मया इदानीम् उक्तम्। तृतीयः अर्थः परोक्षत्वम् इति। परोक्षत्वं च प्रयोक्तृवृत्ति साक्षात् करोमीत्येतादृशविषयताशालि ज्ञान अविषयत्वम्। प्रत्यक्षं नाम किं भवति, यत् साक्षात् करोमीति अनुव्यवसाय विषयत्वं प्रत्यक्षत्वम् इत्येवं भविष्यति। यतः परोक्षत्वं साक्षात् करोमि इत्येतादृशविषयताशालि ज्ञाने यः विषयः न भवति तस्य परोक्षत्वम् इत्येवम् उच्यते। अतः प्रयोक्तृवृत्ति यः शब्दप्रयोगं करोति, प्रयोक्ता नाम यः लिट् शब्दप्रयोगं करोति सः प्रयोक्ता। लिट् शब्दप्रयोक्तुः यत् साक्षात् करोमि इत्येतादृशं ज्ञानं तद्वृत्ति, तादृशप्रयोक्तृवृत्ति यत् साक्षात् करोमि इत्येतादृशविषयताशालि ज्ञानं, साक्षात् करोमि इत्याकारक ज्ञानम्। अतः इत्येतादृशविषयताशालि ज्ञानं नाम साक्षात् करोमि इत्याकारकं यत् ज्ञानं तद्विषयत्वं प्रत्यक्षत्वं, तद् अविषयत्वं परोक्षत्वम् इत्येवं। प्रयोक्त्र एवं अनुव्यवसायः न भवति इति, अनुव्यवसायः यस्मिन् अंशे न भवति इति सः अंशः परोक्षः इत्येव उच्यते। अनुव्यवसायोऽपि कीदृशः, साक्षात् करोमि इत्येतादृश अनुव्यवसायः, साक्षात् करोमि इत्येतादृश अनुव्यवसायस्य यः अविषयः स परोक्षः इत्येवम् उच्यते। इत्येवमस्ति अत्र स्थितिः। इदानीं पुनः इदं द्वयम्, अनयोः द्वयोः अपि क्व अन्वयः इत्येवं तत्र निरूप्यते। इदं द्वयमपि कृतावन्वेति, उभयोः अपि कृतव्येव अन्वयः इत्येवम् अस्ति स्थितिः। एकनिमिषम्। इदं द्वयमपि कृतावन्वेति। इदं नाम अनद्यतनत्वं परोक्षत्वम् इति यद्वयं तद्वयमपि कृतवेव अन्वेति इति। तत्र विशेषः अस्ति, परन्तु आद्यं साक्षात् सम्बन्धेन, द्वितीयं तु स्वसम्बन्धि धात्वर्थावच्छिन्नत्वसम्बन्धेन। आद्यं नाम अनद्यतनत्वम्, अनद्यतनत्वं साक्षात् सम्बन्धेन अन्तिमकृतौ अन्वेति। अन्तिमकृतौ नाम साक्षात् सम्बन्धेन नाम स्वरूपसम्बन्धेन इत्यर्थः। तत्र इतरद्वारकत्वं नापेक्षते। लिडुच्चारणदिन भिन्नदिनं यद्दिने तया पाकः कृतः, सीतया पाकः कृतः तद्दिनं तद्दिनवृत्तित्वं तस्यां कृतौ अस्ति इति कृत्वा साक्षात् सम्बन्धेन वृत्तित्वस्य स्वरूपसम्बन्धेन कृतौ अन्वयः वक्तुं शक्यते। अतः परन्तु आद्यं साक्षात् सम्बन्धेन, द्वितीयं तु स्वसम्बन्धि धात्वर्थावच्छिन्नत्वसम्बन्धेन। द्वितीयं नाम परोक्षत्वम् इति यदस्ति तत्तु स्वसम्बन्धि धात्वर्थावच्छिन्नत्वसम्बन्धेन। स्वं परोक्षत्वं, ससम्बन्धी यः धात्वर्थः तादृशधात्वर्थ अवच्छिन्नत्वं कृतौ अस्ति इत्येवम्। अतः परम्परासम्बन्धः अत्र स्वीक्रियते।
किमर्थं परम्परासम्बन्धः स्वीक्रियते, धात्वर्थः मध्ये किमर्थम् आनीयते इति चेत् तत्र उच्यते चैत्रवृत्तिकृतेः प्रयोक्तृसाक्षात्कार अविषयत्वेन तस्यां तदभावबोधस्य व्यर्थत्वात्। चैत्र इति स्थाने सीता स्वीकृता अस्माभिः। सीतया यदा पाकः कृतः आसीत् सा कृतिः अस्मत् साक्षात्कारविषयिणी एव न भवति। यदा पाकः इत्याद्यपेक्षा नास्ति, प्रमेयमेतावदेव अस्ति, परात्मसमवेतकृतेः अस्मदीयसाक्षात्कारज्ञानविषयत्वं कदाचिदपि न भवति। योगिप्रत्यक्षं मध्ये नानेयं। सामान्यतः लौकिकस्थले लौकिकसन्निकर्षादिना परात्मसमवेतकृतेः साक्षात्कारविषयत्वम् अस्मत्समवेतज्ञानसाक्षात्कारविषयत्वं कदाचिदपि वक्तुं न शक्यते। परात्मनि कृतिः अस्ति इति अनुमानेनैव वक्तव्यं भवति। तत्र प्रत्यक्षेण ज्ञातुं न शक्यते। प्रत्यक्षेण ज्ञातुं न शक्यते इति कृत्वा तत्र किं वक्तुं न शक्यते, साक्षात्कारविषयत्वं वक्तुमेव न शक्यते। तर्हि तत्र प्रतियोगिनः प्रसिद्धिरेव नास्ति, साक्षात्कारविषयत्वमेव वक्तुं न शक्यते चेत् तदभावः कथं तत्र वक्तुं शक्यते इत्येवं श्रमः अस्ति प्रतियोगिनः प्रसिद्ध्यभावे। तर्हि अभावः तत्र निरूपयितुमेव न शक्यते इत्येवमस्ति स्थितिः। अतः किं क्रियते, धात्वर्थं द्वारीकृत्य अन्वयः उच्यते। धात्वर्थस्तु द्रष्टुं योग्यः अस्ति, स्वरूपतः योग्यः अस्ति पाकः। यद्यपि सः भूतकाले आसीत् तद्भवतु नाम, परन्तु क्रियायाः साक्षात्कारविषयत्वं प्रसिद्ध्यते। क्रियायाः नाम तदेव कर्मणः धात्वर्थादिपाकस्य साक्षात्कार प्रयोक्तृवृत्ति इत्याद्यप्यपेक्षा नास्ति, साक्षात्कारविषयत्वं तु अस्ति। साक्षात्कारविषयत्वेन साक्षात् करोमि इत्येतादृशविषयताशानि ज्ञानविषयत्वं तु अस्ति। साक्षात् करोमि इत्यनुव्यवसादिविषयत्वं धात्वर्थे वक्तुं शक्यते, धात्वर्थे तत् प्रसिद्ध्यति इति। अतः तदभावोऽपि तत्र वक्तुं शक्यते। अन्यत्र प्रसिद्ध्यति सीतया यः पाकः कृतः तत्र तु नास्ति, नाम अन्यस्मिन् पाके तादृशविषयत्वादिकं प्रसिद्ध्यति। सीतया यः पाकः कृतः तत्र तु साक्षात्कारविषयताशानि ज्ञानविषयत्वं नास्ति। अतः तादृशज्ञान अविषयत्वं स्वपदेन ग्राह्यं। स्वसम्बन्धी धात्वर्थः ज्ञानविषयत्वं तु अस्मदीयपाके अस्ति। मया क्रियमाणः पाकः मया द्रष्टुं शक्यते, तत्र साक्षात्कारविषयताशानि ज्ञानविषयत्वमेव अस्ति। अविषयत्वं तु त्रेतायुगे सीतया यः पाकः कृतः तादृशधात्वर्थे पाके अस्ति। अतः स्वसम्बन्धी भवति धात्वर्थः, नाम स्वसम्बन्धी नाम स्वं अविषयत्वम्, अविषयत्वाश्रयः अस्ति धात्वर्थः। तादृशधात्वर्थ अवच्छिन्नत्वं सीतायाः या कृतिः अस्ति तस्यां कृतौ वक्तुं शक्यते। धात्वर्थ अवच्छिन्नत्वं सीतासमवेतकृतौ अस्ति इति कृत्वा परम्परया कृतौ अन्वयः वक्तुं शक्यते। अतः चैत्रवृत्तिकृतेः प्रयोक्तृसाक्षात्कार अविषयत्वेन कदाचिदपि तत्र परात्मसमवेतकृतौ साक्षात्कारविषयत्वं वक्तुमेव न शक्यते, तर्हि विषयत्वाभावोऽपि वक्तुं न शक्यते। अतः तस्यां तदभावबोधस्य व्यर्थत्वात्। अतः एवं धात्वर्थं द्वारीकृत्य अन्वयः उच्यते। नाम धात्वर्थं द्वारीकृत्य नाम धात्वर्थं परम्परासम्बन्धघटकत्वेन स्वीकृत्य निरूपणं क्रियते इत्येवम्। अथवा बुध्यतां वा स्वकृतो प्रसिद्धस्य साक्षात्कारविषयत्वस्य तस्याम् अभावः। एकः अपरः पक्षः उच्यते बुध्यतां वा इत्येवं। तत्र साक्षात्कारविषयताशानि ज्ञानविषयत्वं कृतो प्रसिद्धं न वा इत्येव द्रष्टव्यं। यथा इदानीं पूर्वं पाके तत् प्रसिद्धं न वा इति चेत् प्रसिद्धम्। अस्मत्कृतपाके साक्षात्कारविषयताशानि ज्ञानविषयत्वं प्रसिद्धं, तर्हि तदभावः अन्यस्मिन् पाके अस्माभिः उक्तः अस्ति। तद्वत् अत्रापि अस्मदीयकृतौ किं प्रसिद्धं, साक्षात् करोमि इत्येतादृशविषयताशानि ज्ञानविषयत्वं प्रसिद्धम् अस्मदीयकृतौ। तर्हि तदभावः परकृतौ उच्यते चेत् सिद्ध्यसिद्धिभ्यां व्याघातस्य अपेक्षा नास्ति इत्येवम्। अतः बुध्यतां वा स्वकृतौ प्रसिद्धस्य साक्षात्कारविषयत्वस्य तस्याम् अभावः। अतः इदानीं साक्षात् सम्बन्धेनैव अन्वयः वक्तुं शक्यते। तादृशप्रयोक्तृवृत्ति साक्षात् करोमि इत्येतादृशविषयताशानि ज्ञानविषयत्वम् अस्मदीयकृतौ प्रसिद्धं, तादृशविषयत्वाभावः परसमवेतकृतौ अस्ति इति कृत्वा साक्षात् सम्बन्धेनैव तादृशज्ञान अविषयत्वं सीतासमवेतकृतौ अन्वयः वक्तुं शक्यते। तस्यां नाम कृतौ
वक्तुं शक्यते विषयत्वस्य तस्यां कृतौ अभावः वक्तुं शक्यते विषयत्वाभावः कृतौ वक्तुं शक्यते इत्येवम् अभिप्रायः अस्ति इत्येवम् इति प्रतियोगित्वं ननाश इत्यादौ यत्र प्रतियोगित्वं भवति तत्रापि इत्थमेव वक्तव्यं भवति यतोहि तत्र तादृशप्रतियोगित्वं ध्वंसप्रतियोगित्वम् अस्माभिर्नानुभूतमस्ति इत्येवं रूपेण अतः तत्र धात्वर्थं द्वारीकृत्य वा वक्तुं शक्यते तादृशसाक्षात्कार अविषयत्वं भूतकालिकनाशे आसीत् नाशे अस्ति तत्प्रतियोगित्वं तादृशनाशीयत्वम् इत्यपि वक्तुं शक्यते साक्षात् प्रतियोगित्वेव वक्तुं शक्यते यतोहि घटोऽपि न दृष्टः घटध्वंसोऽपि न दृष्टः तर्हि प्रतियोगित्वेपि तत्र वक्तुं शक्यते श्रमः नास्ति यथा योग्यं तत्र अन्वयः तत्र वक्तुं शक्यते इत्येवं ननाश इत्यादिषु स्थलेषु अपि परोक्षत्वस्य अन्वयः एवं भवति अनद्यतनत्वस्य तु सुतरां भवत्येव लिडुच्चारणदिन भिन्नदिनवृत्तित्वं प्रतियोगित्वे अस्ति इत्येवं लिडुच्चारणभिन्नदिनवृत्तित्वं सुतरां वक्तुं शक्यते अतः तदंशेऽपि श्रमः नास्ति अतः इति तस्यामभावः इदानीं परोक्षत्वं कथं परिष्कृतं प्रयोक्तृवृत्ति साक्षात् करोमि तेतादृशविषयताशालि ज्ञानं नाम साक्षात् करोमि इत्यनुव्यवसायः तादृश अनुव्यवसाय अविषयत्वम् इत्येवम् उक्तं तथा सति प्रथमपुरुषे वा मध्यमपुरुषे वा श्रमः नास्ति उपवादितुं शक्यते परोत्मसमवेतकृतेः अस्माकं प्रत्यक्षं नास्ति इत्यादि वक्तुं शक्यते परन्तु उत्तमपुरुषस्थले कथं वक्तुं शक्यते इति प्रश्नः उत्तमपुरुषस्थलेपि तत्र तथा प्रयोगाः भवन्ति विललाप सुप्तोऽहं किल विललाप बहुजगदपुरस्तात् तस्य मत्ता किलाहम् इत्यादौ जगद विललाप बहु भाषणं विलापं कृतवती इत्येवं कृतवान् सुप्तोऽहं कृतवान् इत्येवं बहुजगद अत्र पुरस्तात् तस्य मत्ता किला अहं मत्ता सति अहं काचन स्त्री वदन्ती अस्ति बहुजगद पुरस्तात् तस्य पुरस्तात् बहुजगद बहुभाषणं कृतवती इत्येवम् अत्रापि विललापे इत्यत्रापि तथा इति शब्दप्रयोगाः तत्र भवन्ति उत्तमपुरुषेऽपि तथा प्रयोगाः भवन्ति तत्र पुनः कथं वक्तुं शक्यते यतोहि साक्षात् करोमि इत्येतादृशविषयताशालि ज्ञानविषयत्वमेव अस्ति यतोहि परात्मसमवेतकृतेः प्रत्यक्षं न भवति भूतकाले कृतस्य कर्मणः प्रत्यक्षं न भवति अस्मदीयसाक्षात्कार ज्ञानविषयत्वं न भवति चेदपि तत्र अस्मदीय अनुष्ठितस्य कर्मणः वा धात्वर्थं द्वारीकृत्य इति वा भवतु आचार्यमतानुरोधेन साक्षात् परकृतौ वा भवतु उभयथापि श्रमः अस्ति यतोहि अस्मदनुष्ठितस्य कर्मणः अस्माकं साक्षात् करोमि इत्येतादृशज्ञानविषयत्वम् अस्ति एव अस्मदीयकृतेश्च साक्षात् करोमि इत्येतादृशज्ञानविषयत्वम् अस्ति एव तर्हि अविषयत्वघटितं यत् पारोक्ष्यं तद् तत्र वक्तुं न शक्यते अस्मद्धात्वर्थं द्वारीकृत्यापि वक्तुं न शक्यते कृतौ साक्षादपि वक्तुं न शक्यते पक्षद्वयेपि उत्तमपुरुषस्थले श्रमः अस्ति इत्येवं प्रश्नः उत्तमपुरुषे तत्र समाधानमुच्यते उत्तमपुरुषेऽपि अनवधानेन पारोक्षं द्रष्टव्यम् नाम अयमभिप्रायः सर्वदा अस्माभिः अनुभूयते इति निर्बन्धः नास्ति अनुभूयते यद्यत् अस्माभिः कर्म अनुष्ठितं तत् सर्वम् अस्मदनुभूतं भवति इति निर्बन्धो नास्ति साक्षात्कारविषयीभूतं भवति इति निर्बन्धो नास्ति कः अर्थः इति चेत् कश्चित् पुरुषः मत्तः अस्ति मत्तः सन् किञ्चित् वदति किञ्चित् कर्म अनुतिष्ठति इत्येवं भवति तत्काले साक्षात् यदा एतद् भवति तद् मत्तस्य वारणं भविष्यति तदुत्तर अरे मया तथा उक्तं वा मया तथा कृतं वा इत्येवं सः कृतमित्यपि सः न जानाति मया तथा उक्तमित्यपि सः न जानाति यतोहि सः मत्तावस्थायाम् आसीत् मत्तावस्थायां यद् वदति यच्च करोति तदवस्थातिरिक्त अवस्थायां तु न गृह्यते इत्येवं केचन स्वप्ने चलनं कुर्वन्ति स्वप्नावस्थायां चलनं कुर्वन्ति चलित्वा इतस्ततः अटन्ति स्वप्नावस्थायां भाषणं च कदाचित् कुर्वन्ति तत्काले अस्माभिर्भाषणं कृतमिति तैः नैव गृह्यते उत्थाय स्वप्नादुत्थाय जाग्रदवस्थायां
अस्माभिः भाषणं कृतं वा, उत्थाय गतं वा इति मम तु तथा नैव अभात्। अहम् उत्थाय गतवान् इति मया नैव गृहीतम्, अथवा स्वप्नकाले भाषणं कृतमिति तु मया नैव गृहीतम् इत्येवं कदाचित् तत्र वदन्ति। तदभिप्रायेण अत्र वक्तुं शक्यते। अतः उत्तमपुरुषेऽपि कदाचित् अनवधानं भवति मत्तावस्थायां, स्वापावस्थायां मत्तावस्थायाम् इत्येवम् ईषत् अनवधानं भवति। तादृश अनवधानमस्ति इति कृत्वा साक्षात् करोमि इत्येतादृशविषयताशालि ज्ञान अविषयत्वं स्वकीयकर्मणः, स्वेन अनुष्ठितस्य कर्मणः, स्वस्याः कृतेः, स्वकीयायाः कृतेः अपि तत्र तादृशज्ञान अविषयत्वं परोक्षं वक्तुं शक्यते। अनवधानावस्थायां तु सुतरां वक्तुं शक्यते, श्रमः नास्ति इत्येवम्। अतः सुप्तोऽहं किल विललाप इत्यादिषु स्थलेषु तथा विलला इत्यादि वक्तुं शक्यते। परबोधेन विशेषतः ज्ञातव्यम्। अतः किञ्चित् लिङ्गं दृष्ट्वा तदनुमातव्यं भवति इति। तथा किञ्चित् जातं स्यात्, मया तथा अनुष्ठितं स्यात्, मया तथा उक्तं स्यात् इत्येवम् अनुमातव्यं भवति। तत्र साक्षात् करोमि इत्येतादृश ज्ञानविषयत्वं तु न भवति। अतः तत्रापि पारोक्षं वक्तुं शक्यते एव इत्येवम् अभिप्रायः उक्तः। तत्र अर्थत्रयं निरूपितं, त्रयाणामप्यर्थानां परिष्कारः उक्तः, अन्वयः को भवति इत्यप्यंशः तत्र निरूपितः। इदानीं शक्तिः कीदृशी इति विचार्यते। शक्तिस्तु अर्थत्रये प्रत्येकम्। भूतत्वे अन्या शक्तिः, अनन्तरम् अनद्यतनत्वे अन्या शक्तिः, परोक्षत्वे अन्या शक्तिः। किमर्थम्? विशेषणविशेष्यभावे विनिगमनाविरहात्। तत्र भूतत्व एतत् भूतत्वविशिष्ट अनद्यतनत्वविशिष्ट परोक्षत्वम् इति वा, अथवा भूतत्वविशिष्ट परोक्षत्वविशिष्ट अनद्यतनत्वमिति वा, अनद्यतनत्वविशिष्ट भूतत्वविशिष्ट परोक्षत्वमिति वा, अथवा अनद्यतनत्वविशिष्ट परोक्षत्वविशिष्ट भूतत्वमिति वा, परोक्षत्वविशिष्ट भूतत्वविशिष्ट अनद्यतनत्वमिति वा, परोक्षत्वविशिष्ट अनद्यतनत्वविशिष्ट भूतत्वमिति वा इति विशेषणविशेष्यभावे विनिगमनाविरहः अस्ति। षोढानिरूपणं कर्तुं शक्यते, अर्थत्रयमस्ति इति कृत्वा षोढा तत्र निरूपणं कर्तुं शक्यते इत्यस्ति स्थितिः। अतः तत्र विनिगमनाविरहात् षट् शक्तयः स्वीकार्याः स्युः। षण्णां शक्तीनां स्वीकारापेक्षया पृथक् पृथक् शक्तित्रयं भवतु इत्येवम्। अतः शक्तिस्तु अर्थत्रये प्रत्येकं, विशेषणविशेष्यभावे विनिगमनाविरहात्। यदि तु अत्र एतेषां समनीयतत्वमस्ति, भूतत्वविशिष्ट अनद्यतनत्वविशिष्ट परोक्षत्वमिति वा भवतु, यत् षट् वैशिष्ट्य रूपं तत्र निरूपितं, विशेषणविशेष्यभावापन्नं षट् रूपं यद् निरूपितं, तेषां समनीयतत्वमस्ति इति कृत्वा समनीयतत्वात् अवच्छेदकभेदो नास्ति। अतः तत्र एका शक्तिर्भवति किल इत्यदि उच्यते चेदपि दिनकर्यां यथा तत्र निरूपितं, दिनकर्यां शक्तिनिरूपणकाले शक्तिर्नाम वह्निशक्तिः, दाहशक्तिखण्डनकाले यत्र गौरवम् आपादितं तथापि गौरवं भवत्येव इत्येवम् आपादितं, कार्यकारणभाव भेदः भवत्येव, नास्ति चेदपि न भवति इत्युच्यते। विनिगमनाविरहे सति पृथक् कल्पनीयं भवति। पृथक् नाम प्रत्येकं कार्यकारणभावः वक्तव्यश्चेदपि कारणतावच्छेदक शक्यतावच्छेदकधर्मः एकः एव। भूतत्वविशिष्ट अनद्यतनत्वविशिष्ट परोक्षत्वं, परोक्षत्वविशिष्ट अनद्यतनत्वविशिष्ट भूतत्वम् इत्युच्यते चेत् समनीयतत्वात् अनयोः ऐक्यमस्ति। समनीयतत्वात् ऐक्यम्, ऐक्यात् तत्र एकः एव अस्ति इति वक्तुं शक्यते। अतः शक्यतावच्छेदकभेदो नास्ति। शक्यतावच्छेदकभेदः नास्ति इति कृत्वा किं वक्तुं शक्यते? शक्यतावच्छेदकभेदः अत्र न वर्तते। शक्यतावच्छेदकभेदस्य अभावात् एका एव शक्तिरिति वक्तुं शक्यते किल इति यदि उच्यते अग्रे, एवं यदि कोटिक्रमः भवति तर्हि एवम् अयं ग्रन्थः वारणीयः। तथा सति शक्यतावच्छेदकं गुरुभूतं, लघुभूतेन शक्यतावच्छेदकेनैव उपपत्तं, गुरुभूतशक्यतावच्छेदकं न ग्राह्यमित्येवं रीत्या अत्र प्रत्येकं शक्तिः इत्यपि वक्तुं शक्यते। अतः विशेषणविशेष्यभावे दिनकरयुक्तरीत्या अत्र उपपादनं कर्तुं शक्यते, गौरवं नास्ति इत्यपि। अतः इति अत एव यस्मात् पृथक् शक्तिरस्ति, यस्माद् विनिगमनाविरहः अस्ति, पृथक् शक्तिरिति न, यस्माद् विनिगमनाविरहः अस्ति तस्मादेव उक्तदिनस्य उक्तक्षणेऽपि न विशेषणता विनिगमनाविरहात्।
उक्तदिनस्य उक्तक्षणे इत्यस्य कः अर्थः? तत्र एतेषाम् एतत् ईषदेवम् अवतरणीयं भवति। एतद् वाक्यं नाम इयं पङ्क्तिः। तत्र पूर्वं क्षणघटितं भूतत्वम् उक्तम्। लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणवत्वम् इति भूतत्वस्य परिष्कारः उक्तः। तत्र क्षणः घटकत्वेन आसीत्। एवञ्च अनद्यतनत्वपरिष्कारे लिडुच्चारणदिनभिन्नदिनवृत्तित्वम् इत्येवमस्ति। तत्र लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणः भूतक्षणः अस्ति। अयं क्षणः क्व भवति इति चेत् अस्मिन् दिने भवति। लिडुच्चारणदिनभिन्नदिने अपेक्षते। मिगस्ति लिडुच्चारणदिनापेक्षया भिन्नदिने लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणः अपेक्षते इत्येवम्। अतः इदानीम् अत्र विशेषणविशेष्यभावः वक्तुं शक्यते। उक्तदिनस्य उक्तक्षणे विशेषणता भवतु। उक्तदिनं नाम लिडुच्चारणदिनभिन्नं दिनं। तद्दिनीयः यः लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणः इत्यदि उच्यते तर्हि तत्र विशेषणविशेष्यभावः वक्तुं शक्यते। नाम किं कृतं? भूतत्व अनद्यतनत्वयोः मेलनं कृतमस्ति। अनद्यतनत्वविशिष्टभूतत्व नाम तत्र विशिष्टमित्यस्य तथा अनद्यतनत्वम् इति यदस्ति तत्र दिन इति दिनपर्यन्तमेव स्वीकृत्य तथा वक्तव्यं। लिडुच्चारणदिनभिन्न दिनीयः यः तादृशदिनसम्बन्धी यः दिने विद्यमानः यः लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणः इत्यदि उच्यते। तर्हि अनुपपत्तिर्नास्ति, स्वरसतः उपपद्यते। कथमिति चेत् सीता पपाच इति स्थलं स्वीक्रियते चेत् लिडुच्चारणदिनम् एतद्दिनं, तद्दिनभिन्नं दिनं त्रेतायुगीयं दिनं, तद्दिने विद्यमानः यः लिडुच्चारणकालीनः ध्वंसः तद्दिने विद्यमानस्य क्षणस्य ध्वंसः तत्प्रतियोगित्वं तस्मिन् क्षणे अस्ति। अतः दिनवृत्तित्वं क्षणे वक्तुं शक्यते। नाम तादृशदिने विद्यमानः क्षणः इत्येवं वक्तुं शक्यते। अतः उक्तदिनस्य उक्तक्षणे विशेषणता भवतु। दिनम् एतत् क्षणे विशेषणं स्वीक्रियते। नाम अनद्यतनत्वं भूते विशेषणम् इति स्वीक्रियते। अतः तत्र विशेषणविशेष्यभावः वक्तुं शक्यते किल। विनिगमनविरहः इति कथम् इति प्रश्ने सति एवं विशेषणविशेष्यभावः विनिगमनविरहः कथमिति न, एवं विशेषणविशेष्यभावः वक्तुं शक्यते। तस्मात् एका एव शक्तिर्भवतु इत्येवं कदाचित् ब्रूयात्। अतः तत्र उच्यते तत्रापि विनिगमनविरहः अस्ति। अत एव अयं पक्षोऽपि नादर्तव्यः इत्येवम्। अत एव नाम किं विनिगमनविरहादेव इत्यर्थः। किमर्थं तत्रापि वक्तुं शक्यते दिनं क्षणे विशेषणं वा क्षणः दिने विशेषणं वा। लिडुच्चारणभिन्नं दिनं कीदृशमपेक्षते? एतत् क्षणवत् दिनमपेक्षते, एतत् क्षणयुक्तदिनमपेक्षते इत्येवं। नाम लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणः यः वर्तते, लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षण विशिष्टं यत् लिडुच्चारणदिन भिन्नदिनम् इत्येवम् अपि तत्र विनिगमनाविरहः अस्ति। क्षणविशिष्टः दिनमिति वा दिनविशिष्टं क्षणमिति वा दिनविशिष्टः क्षणः इति वा इत्यत्र विनिगमनाविरहः। अतः तादृशविनिगमनाविरह उभयथापि वक्तुं शक्यते। तत्र सर्वदा अनेन लघुभूतेन महतः अवच्छेदः इत्यादि नास्ति। महतः अपि लघुभूतस्य अवच्छेदः इत्येवमपि सम्भाव्यते। क्षणावच्छिन्नं दिनम् इत्यपि सम्भाव्यते। तादृश लिडुच्चारणकालीन ध्वंसप्रतियोगि क्षणावच्छिन्नं दिनमित्यपि सम्भाव्यते। तद्दिनावच्छिन्नः क्षणः इत्यपि सम्भाव्यते। उभयथापि सम्भाव्यते। दिनावच्छिन्नः क्षणः इत्यपि सम्भाव्यते, क्षणावच्छिन्नं दिनमित्यपि सम्भाव्यते। अतः दिनस्यैव विशेषणत्वं क्षणस्य विशेषत्वम् इति वक्तुं न शक्यते। क्षणस्यापि विशेषणत्वं दिनस्य विशेषत्वम् इत्यपि वक्तुं शक्यते इति कृत्वा अत्रापि विनिगमनविरहः अस्ति। अतः उक्तदिनस्य उक्तक्षणेपि विशेषणत्वम् अतः विशेषणविशेष्यभावः वक्तुं शक्यते किल इति न युज्यते। तत्रापि विनिगमनविरहः अस्ति एव इत्येवं रूपेण अत्र निरूपणं दृष्टमस्ति अस्माभिः। अतः लिडर्थः अत्र प्रत्येकं शक्तिरेव वक्तव्या इत्येवं। त्रिष्वपि अर्थेषु प्रत्येकं शक्तिर्वक्तव्या इत्येवम् अंशः दृष्टः। आहत्य लिडर्थः तदन्वयप्रकारः सर्वोऽपि अस्माभिः मूलानुरोधेन दृष्टः। इदानीं व्याख्यानं